नमस्ते वक्रतुण्डाय भक्तसंरक्षकाय च सर्वाधीशाय सर्वाय गणानां पतये नमः। अव्यक्ताव्यक्तरूपाय सत्यासत्याय ते नमः। समाय विषमायैव विघ्नेशाय नमो नमः। आत्मनेनात्मने तुभ्यं निर्गुणाय गुणात्मने नामरूपधरायैव द्वाभ्यां हीनाय ते नमः। अनन्तोदरसंस्थाय नानाभोगकराय च भोगहीनाय सर्वत्र स्वानन्दपतये नमः। मायाधाराय वै तुभ्यं मायाहीनाय ते नमः। मायिनां मोहकाराय सर्वज्ञाय च ते नमः। सर्वसिद्धिधरायैव सिद्धीनां पतये नमः। सिद्धिहीनाय सिद्धाय सिद्धानां पतये नमः। जगन्मयाय वै तुभ्यं जगदिज्ञाय ते नमः। कर्मणां फलदात्रे च कर्मरूपाय ते नमः। कर्महीनाय ते ज्ञान ज्ञानदात्रे नमो नमः। ज्ञानिनां ज्ञानकर्त्रे च ज्ञानहीनाय ते नमः। चतुर्विधधरायैव चतुर्विधमयाय च चतुर्विधविहीनाय स्वसंवेद्याय ते नमः। पाशाङ्कुशधरायैव दन्ताभयधराय च चतुर्भुजाय वैशूर्प श्रुतये तुन्दिलाय च। महते चैकदन्ताय महतां च महीयसे लघवे लघुरूपाय लघूनां लाघवे नमः। गजवक्त्राय देवाय ब्रह्मणे ब्रह्मरूपिणे ब्रह्मणस्पतये चैव ब्रह्मदात्रे नमो नमः। किमस्माभिः स्तुतिः कार्याय पारगुणराशये नमो नमो गणेशाय त्वं तुष्टो भव सर्वदा। कृताञ्जलिपुटा सर्वे ऋषयश्च स्थिता पुरः तान् त्वष्टा गणराजस्तु हृष्टः सन प्रत्युवाच। भोस्तत्त्वानि सर्वाणि वरं ब्रूत हृदीप्सितं तपसाहं प्रसन्नतुष्टो भक्त्या स्तोत्रेण भावतः। भव भवत्कृतमिदं स्तोत्रमतिप्रीतिकरं मम सर्वसिद्धिप्रदं चैव पठते शृण्वते भवे। विद्याकामो लभेद्विद्यां धनकामो धनं लभेत् स्त्रीकामं स्त्रियमाप्नोति पुत्रकामः सुपुत्रकाम्। मुक्तिकामो लभेन्मुक्तिं जयकामो जयं लभेत् अस्य स्तोत्रस्य पठनात् वाञ्छित लभते परम्। इति तत्त्वैकृता गणेशस्तुतिः समाप्ता। नमस्ते वक्रतुण्डाय भक्तसंरक्षकाय च सर्वाधीशाय सर्वाय गणानां पतये नमः। अव्यक्ताव्यक्तरूपाय सत्यासत्याय ते नमः। समाय विषमायैव विघ्नेशाय नमो नमः। आत्मनेनात्मने तुभ्यं निर्गुणाय गुणात्मने नामरूपधरायैव द्वाभ्यां हीनाय ते नमः। अनन्तोदरसंस्थाय नानाभोगकराय च भोगहीनाय सर्वत्र स्वानन्दपतये नमः। मायाधाराय वै तुभ्यं मायाहीनाय ते नमः। मायिनां मोहकाराय सर्वज्ञाय च ते नमः। सर्वसिद्धिधरायैव सिद्धीनां पतये नमः। सिद्धिहीनाय सिद्धाय सिद्धानां पतये नमः। जगन्मयाय वै तुभ्यं जगदिज्ञाय ते नमः। कर्मणां फलदात्रे च कर्मरूपाय ते नमः। कर्महीनाय ते ज्ञान ज्ञानदात्रे नमो नमः। ज्ञानिनां ज्ञानकर्त्रे च ज्ञानहीनाय ते नमः। चतुर्विधधरायैव चतुर्विधमयाय च चतुर्विधविहीनाय स्वसंवेद्याय ते नमः। पाशाङ्कुशधरायैव दन्ताभयधराय च चतुर्भुजाय वैशूर्प हृतये तुन्दिलाय च। महते चैकदन्ताय महतां च महीयसे लघवे लघुरूपाय लघूनां लाघवे नमः। गजवक्त्राय देवाय ब्रह्मणे ब्रह्मरूपिणे ब्रह्मणस्पतये चैव ब्रह्मदात्रे नमो नमः। किमस्माभिः स्तुतिः कार्याय पारगुणराशये नमो नमो गणेशाय त्वं तुष्टो भव सर्वदा। कृताञ्जलिपुटा सर्वे ऋषयश्च स्थिता पुरः तान् द्वष्टा गणराजस्तु हृष्टः सन प्रत्युवाच। भोस्तत्त्वानि सर्वाणि वरं ब्रूत हृदीप्सितं तपसाहं प्रसन्नतुष्टो भक्त्या स्तोत्रेण भावतः। भवत्कृतमिदं स्तोत्रमतिप्रीतिकरं मम सर्वसिद्धिप्रदं चैव पठते शृण्वते भवे। विद्याकामो लभेद्विद्यां धनकामो धनं लभेत् स्त्रीकामं स्त्रियमाप्नोति पुत्रकामः सुपुत्रकामः। मुक्तिकामो लभेन्मुक्तिं जयकामो जयं लभेत् अस्य स्तोत्रस्य पठनात् वाञ्छित लभते परम्। इति तत्त्वैकृता गणेशस्तुतिः समाप्ता। नमस्ते वक्रतुण्डाय भक्तसंरक्षकाय च सर्वाधीशाय सर्वाय गणानां पतये नमः। अव्यक्ताव्यक्तरूपाय सत्यासत्याय ते नमः। समाय विषमायैव विघ्नेशाय नमो नमः। आत्मनेनात्मने तुभ्यं निर्गुणाय गुणात्मने नामरूपधरायैव द्वाभ्यां हीनाय ते नमः। अनन्तोदरसंस्थाय नानाभोगकराय च भोगहीनाय सर्वत्र स्वानन्दपतये नमः।